अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः। अशास्त्र विहितं घोरं तप्यन्ते ये तपः जनाः दम्भ अहंकार संयुक्ताः काम राग बल अन्विताः। अशास्त्रविहितं घोरम् अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कामरागबलान्विताः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः।